दर्शयामि, गृह्णाचमनं समर्पयामि, नैवेद्यं समर्पयामि। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं वर्धेन परिषिञ्चामि। अमृतमस्तु, अमृतोपस्पति महागणाधिपते नमो नमः। सेवफलान् समर्पयामि। ॐ प्राणान् स्वाहा, ॐ अपानान् स्वाहा, ॐ यानान् स्वाहा, ॐ दानान् स्वाहा, ॐ समानान् स्वाहा, ब्रह्मणे स्वाहा। हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि, शुद्धाचमनं समर्पयामि, ताम्बूलं समर्पयामि। ॐ भोगे फलस्य कर्पूरैर्नागवल्लैररेन्द्र मुक्तानूलद्वारि गन्धाम्बूलं प्रतिदर्शनां सम्राजञ्च विराजञ्च विश्रेर्यासनगृहे लक्ष्मीरास्तस्यामुधेतयामासगरुडामदे महागणाधिपते नमः। कर्पूरमङ्गलनीराजनं दर्शयामि, शुद्धाचमनं समर्पयामि, नमस्करोमि। हर नमः पार्वतीपतये, हर हर महादेव हर, गजानन महाराज की जय। सुमुखश्चेकदन्तश्च कमला करकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः बालचन्द्रो गजाननः वक्रतुण्डः हेरम्बस्कन्दपूरुणः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेदे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। महागणाधिपतये नमो नमः। सुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि। प्रदक्षिणपूर्वकनमस्कारान् सर्वोपचारान् समर्पयामि। अनया यावच्छिक्तध्यानवाहनानि षोडशोपचारपूजाक भगवान् सर्वात्मकः श्री महागणपति सुप्रेत सुप्रसन्नो वरदो भवत। उत्तरेण भकर्मण्य विघ्नवस्तु भवन्त प्रबन्ध उत्तरेण भकर्मण्य विघ्नवस्तु। महागणाधिपति प्रसादं सरसा गृह्णामि। सहस्रवरमा देवी षडमूलाणदाङ्कुर सर्वगुं हरत मे पापं दूर्वा दुष्प्रणादिनी। महागणाधिपतये नमो नमः। महागणपति प्रसाद सिद्धिद्वारा समस्त सन्मङ्गलानि भवन्तु। ॐ पूर्वोक्ते गणविशेषण विशिष्टायां शुभतिथौ परमेश्वरमुद्दिश्य परमेश्वर प्रीत्यर्थं पूर्वसङ्कल्पित प्रकारेण श्री हनुमत् सीता लक्ष्मण भरत शत्रुघ्न परिवार समेत सीतारामचन्द्र स्वामी परिपूर्ण अनुग्रह कटाक्ष सिद्ध्यर्थं भगवत कैङ्कर्यार्थं भगवत प्रीत्यर्थं अस्मिन् दिवसे महामुक्कोटेकादश महापर्वण पुण्यसमये श्री सीतारामचन्द्र स्वामी देवतामुद्दिश्य सीतारामचन्द्र स्वामी देवता प्रीत्यर्थं यथाशक्त्यभिषेकाख्यं कर्म करिष्ये। आदौ निर्विघ्नेन मनसमावाप्त्यर्थं महागणपतिस्मरणं करिष्ये। ॐ निषसीद गणपते गणेषु त्वामाहरुप्रथमं कवीनां नरुते त्वत्क्रीडे किञ्चनारे महामर्कं भगवन् चित्रवर्च। महागणाधिपतये नमो नमः। ॐ विश्वक्सेनाय नमः। प्रार्थना नमस्कारान् समर्पयामि। अथ श्रीरामप्रार्थना। ॐ ध्यानं। वामाङ्गस्थितजानकी परिलसत्कोदण्डदण्डं करे चक्रं चोरध्वकरेण बाहुयुगले शङ्खं शरं दक्षिणे बिभ्राणो जनजाजपत्रणयनं भद्रार्धमूर्धस्थगङ्गेयूरादिविभूषितौ रघुवरौ सौमित्रियुक्तं भजे। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। सीतारामचन्द्र स्वामिने नमो नमः। ध्यायामि, ध्यानं समर्पयामि, आवाहयामि, आवाहनं समर्पयामि, नवरत्नगणदेवसिंहासनं समर्पयामि, पादयोः पाद्यं समर्पयामि, हस्तयोः अर्घ्यं समर्पयामि, शुद्ध आचमनं समर्पयामि। अथ पञ्चामृतस्नानम्। ॐ आप्यायस्वमिन्दमसोम विश्वाभिरोतिभिः भवानः सप्रथस्तमः।